ईशेर्तोर्जयत्वा भाजवस्थो भाजवस्थदेवो वत्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। हरिः ॐ हरिः ॐ। अग्नाय हिवीतये गृह्णानो हव्यधादये निहोता सस्य परिगृषि। हरिः ॐ हरिः ॐ। सन्नो देवीरभीष्टय आपो भवन्तु पीतये संज्ञोरभिस्रवन्तु नः। हरिः ॐ हरिः ॐ। ओमित्यग्रे व्याहरेत् नमयति पश्चात् नारायणायेत्युपरिष्ठात्। ओमित्येकाक्षरम् नमयति द्वे अक्षरे नारायणायेति पञ्च अक्षराणि। एतद्वै नारायणस्याष्टाक्षरं पदं योगवै नारायणस्याष्टाक्षरं पदमध्येति अनवभ्रुवः सर्वमायुरेति मुदते प्राजापत्यं रायष्पोषङ्गौपत्यं ततोमृतत्वमश्नुते ततोमृतत्वमश्नुत इति एवं वेद इत्युपनिषदे। अथ कर्माण्यचरात्यानि गृह्यन्ते उदकेन पूर्वपक्षाः पुण्याकेशिकार्याणि यज्ञोपवेदिना प्रदक्षिणम्। इच्छामोहिमहाभागं रघुवीरं महाबलं जयनमगदायान्तं रामं चत्राव्रतननं सन्दृष्ट्वा शत्रुहन्तारं महर्षीणां सुखावगं बभूपकृष्ट्वा वैदेही भर्तारं परिजस्वजे। सर्वलोकशरण्याय राघवाय महात्मने निवेदकितुमां क्षिप्रं विभीषणमुपस्थितम् दासामाविरभूः सौरिस्मयमानमुखाम्बुजः पीताम्बरधरस्रग्भिः साक्षात् मन्मथमन्मथः। वैकुण्ठेदपरे लोके श्रिया सार्थं जगत्पतिः आस्ते विष्णुरचिन्त्यात्मा भक्तैर्भगवतैः सह। ज्योतींषि विष्णुर्भुवनानि विष्णुर्वनानि विष्णुर्गिरयोधिषस्य नद्यः समुद्रास्य स एव सर्वम् यदस्येन्नास्ति हि विप्रवर्या। मायावीपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सगमोददे वेङ्कटाद्रिसमंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। नमस्तस्मै वराहाय लीलयोद्धरदे महीं पुरमध्यगतो यस्य मेरुघनघनायते फाल्गुने मासि पूर्णायाम् उत्तरक्षयन्तु वासरे। गोविन्दराजो भगवान् प्रादुरासीन्महामुने पद्मापद्मसरो मध्ये प्रसन्नवदने क्षण प्रादुरासीर्जगन्नाथं पश्यन्ति प्रियदर्शन। भोगिराजगिरिं गत्वा स्वामी पुष्करणीतटे रमते रमयैकान्ते रमणीये श्रियपतिः। சின்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீழ்கடலுள் இன்னும் புனையாம் அணிவிளக்காம் பூம்பட்டாம் புல்கமனையாம் திருமார்கரவு. சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீழ்கடலுள் என்னும் புனையாம் அணிவிளக்காம் பூம்பட்டாம் புல்கமனையாம் திருமார்கரவு. புனசங்கரதாங்ககல்பகத்வஜாரவிந்தாங்குசவஜ்ரலாஞ்சனம் त्रिविक्रमत्वच्छरणाम्भुजद्वयमदीयमूर्धानम् अलङ्करिष्यति। ॐ अखिलभुवनजन्मस्तेमभङ्गादिलीले विणदविविधभूतव्रातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् श्रीमुषिभक्तिरूपा। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। श्रीमाधवाङ्ग्रिजलजत्वय नित्यसेवा प्रेमाभिलाषय पराङ्कुशपादभक्तं कामादिदोषकरमात्मपदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूर्धना। चरणमुपगतानां मानवानां सुराणाम् अभयवरदमीशं सच्चिदानन्दरूपम् दिनकर शतकोटि प्रज्ञ कोटीररत्नं द्वितिललित पदाब्जं भावये श्रीनिवासं। आदिदेव जगन्नाथ पुराण पुरुषोत्तम अनन्ततेव देवेशा नमस्ते गरुडध्वज। श्रीनगर्यां महापुर्यां ताम्रवर्णुत्तरे तटे तिन्त्रिणी मूलधाम्ने श्रीषटकोपायमङ्गलं विश्वाराधित वेङ्कटेश वरद श्रीमन्दया वारिदे
स्वामिन्नर्भुतचर्यवागममिदं पञ्चाङ्गमागर्ण्यताम् सौमुख्यात् मम दीयसन्निधि भवं न्यशृण्वदां देहिनाम् आरोग्यादि ममोघसम्पदुपये कुर्वन्ति सर्वे ग्रहाः अद्योदय शृणुदमाहर्ताण्डमण्डलोदयादि स्वस्ति श्रीचान्द्रमाणेन श्रीशार्वरिनाम संवत्सरः उत्तरायणे हेमन्त ऋतुः पुष्यमासः ఆంగ్ల సంవత్సరం 2021 నేడు ఫిబ్రవరి నెల 7వ తేదీ తై నెల 25వ తేదీ ఆదివారము దశమి 043 తదుపరి ఏకాదశి 55 45 జ్యేష్ఠ నక్షత్రము 25 33 వ్యాఘ్రనామయోగము 20 30 విష్టికరణము 043 స్మార్త ఏకాదశి భోగ్యం 055 రేపటి దినము ఫిబ్రవరి నెల 8వ తేదీ తై నెల 26వ తేదీ సోమవారము ద్వాదశి 51 25 మూలా నక్షత్రము 22 25 ఘర్షణం నామయోగము 13 27 కౌళవకరణము 23 37 వైష్ణవ మాధ్వ ఏకాదశి భోగ్యం 046 పునఃశ్రవణము నేడు ఫిబ్రవరి నెల 7వ తేదీ తై నెల 25వ తేదీ ఆదివారము దశమి 043 తదుపరి ఏకాదశి 55 45 జ్యేష్ఠ నక్షత్రము 25 33 వ్యాఘ్రనామయోగము 20 30 విష్టికరణము 043 స్మార్త ఏకాదశి భోగ్యం 055 కాళే వర్షదు వర్జన్య పృథివీ సస్యజాలిని దేశోయం క్షోభరహితో బ్రాహ్మణా సంతు నిర్భయాః స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యార్యేణ మార్గేణ మహిం మహీషాః గో బ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు. ఓ